षडाधारपङ्केरुहान्तर्विराजत् सुषुम्नां करालेति तेजोल्लसन्तीं सुधामण्डलं द्रावयन्तीं पिबन्तीं सुधामूर्तिमीडे चिदानन्दरूपां ज्वलत्कोटिबालार्कभासारुणाङ्गीं सुलावण्यशृङ्गारशोभाभिरामाम् महापद्मकिञ्जल्कमध्ये विराजत्रिकोणे निषण्णां भजे श्रीभवानीं क्वणत्किङ्किणीनूपुरोद्भासिरत्नप्रभालीडलाक्षार्द्र पादाब्जयुग्मम् अजेशाच्युताध्ये सुरैः सेव्यमानाम् महादेवी मन्मूर्ध्नि ते भावयामि। सुषोणाम्बराभद्दनीवी विराजन्महारत्नकाञ्चीकलापं नितम्बम् स्फुरद्दक्षिणावर्तनाभिं चतिस्रो वलीरम्बते रोमराजिं भजेऽहम्। लसद्वृत्तमुत्तुङ्गमाणिक्यकुम्भोपमश्रीस्तनद्वन्द्वमम्बाम्बुजाक्षी भजे दुग्धपूर्णाभिरामं तवेदं महाहारदीप्तं सदा प्रस्नुतास्यम्। शिरीषप्रसून्नोलसद्बाहुदण्डैः ज्वलद्बाणकोदण्डपाशाङ्कुशैश्च चलत्कङ्कणोदारकेयूरभूषोज्ज्वलद्भिर्लसन्तीं भजे श्रीभवानीं। शरत्पूर्णचन्द्रप्रभापूर्णबिम्बादरस्मेरवक्त्रारविन्दां सुशान्तां सुरत्नावलीहारताटङ्कशोभां महासुप्रसन्नां भजे श्रीभवानीं। सुनासापुटं सुन्दरभ्रूललाटं तवौष्ठश्रियं दानदक्षं कटाक्षं ललाटोल्लसद्गन्धकस्तूरिभूषं स्फुरच्छ्रीमुकाम्भोजमीडेऽहमम्बा। चलत्कुन्तलान्तर्भ्रमद्भृङ्गबृन्दं घनस्निग्धं मिल्लभूषोज्ज्वलं ते स्फुरन्मौलिमाणिक्यबद्धेन्दुरेखा विलासोल्लसद्दिव्यमूर्धानमीडे। इति श्रीभवानी स्वरूपं तवेदं प्रपञ्चात्परं चातिसूक्ष्मं प्रसन्नं स्फुरत्वं बडिम्बस्य मे हृत्सरोजे सदा वाङ्मयं सर्वतेजोमयं च। गणेशानि माध्याखिलैः शक्तिवृन्दैः कृतां वै स्फुरच्चक्रराजोल्लसन्तीं परां राजराजेश्वरि त्रैपुरि त्वां शिवाङ्कोपरिस्थां शिवां भावयामि। त्वमर्कस्त्वमिन्दुस्त्वमग्निस्त्वमापः त्वमाकाशभूवायवस्त्वं महत्त्वं त्वदन्यो न कश्चित् प्रपञ्चोऽस्ति सर्वं त्वमानन्दसंवित्स्वरूपं भजेऽहम्। श्रुतीनामगम्ये सुवेदागमग्ना महिम्नो न जानन्ति पारं तवाम्बा स्तुतिं कर्तुमिच्छामि ते त्वं भवानी। शमस्वेदमत्र प्रमुग्धः किलाहम्। गुरुस्त्वं शिवस्त्वं च शक्तिस्त्वमेव त्वमेवासि माता पिता च त्वमेव। त्वमेवासि विद्या त्वमेवासि बन्धुः गतिर्मे मतिर्देवि सर्वं त्वमेव। शरण्ये वरेण्ये सुकारुण्यमूर्ते हिरण्योदराज्यैरगण्ये सुपुण्ये भवारण्यभीतेश्च मां पाहि भद्रे। नमस्ते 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 भवानी। इति मां महच्छ्री भवानी भुजङ्गस्तुतिं यः पठेत् भक्तियुक्तश्च तस्मै स्वकीयं पदं शाश्वतं वेदसारं श्रियं चाष्टसिद्धिं भवानी ददाति। भवानी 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 त्रिवारम् उदारं मुदा सर्वदा ये जपन्ति। न शोको न मोहो न पापं न भीतिः कदाचित् कथंचित् कुतश्चित् जनानां कदाचित् कथंचित् कुतश्चित् जनानाम्।